ओम श्री विष्णु सहस्रनाम स्तोत्रम् अथ ध्यानम् तमालश्यामलतनुं पीत कौशेयवाससं वणमूर्तिर्मयं देवं ध्यायेन्नारायणं विभुं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविद्येनगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूताना आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिर शान्तनवमं पुनरेवाभ्य भाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुमार्नवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते सन्तुर्जन्म संसार बन्धनात्। भीष्मोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तवन्नाम सहस्रेण पुरुषः सततोत्थित तमेव चार्चय नित्यं भक्त्यो पुरुषमव्ययम् ध्यायनस्तु वन्यमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैर्चन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। विष्णोर्नाम सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप तथा देवो भगवान् देवकीसुतः विष्णुं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूप दैत्यान्तं नमामि पुरुषोत्तमम्। अथ विष्णुसहस्रनाम प्रारंभ। ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभु भूतकृत भूतभृद्भावो भूतात्मा भूतभावन भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिनिर्धिर्व्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्ठः स्तविरो ध्रुवः अग्राः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दन प्रभूत स्त्री ककुब्धाम पवित्रं मंगलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदन ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रम अनुत्तमो दुराधर्षः कृतघ्नः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभव अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिर्मेयात्मा सर्वयोग विनिसृतः वसुर्वसु मनः सत्यः
समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शचीश्रवः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट चतुर्भुज भ्राजिष्णु भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर् अमोघः शुचिरोर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महादृढः महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचि धर्मनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदकसिंहः संधाता संधिमान् स्थिर अजो दुर्मशणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमोधाम सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाच स्फतिरुदारधि अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः संप्रमर्दन अह संवर्तको वह्निर् अनिलो धरणीधर सुप्रसादः प्रसन्नात्मा विश्वधृग्वी विश्वभुग्वी भुः सत्कर्ता सत्कृतः साधुर् जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छ्छि सिद्धार्थः सिद्धिसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महीन्द्रो वसुदो वसुः नैकरूपो बृहदरूपः शिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः सिद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशु भास्करद्युति अमृतांशु भवो भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पवनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिक्रतुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तर्जित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधात् कृत्कर्ता विश्वबाहुर्महीधर अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्धरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरव्रत मर्दिर्दो वृद्धात्मा महाक्षो गरुणध्वज अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवान् मिताशनः उद्भवः शोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परिर्धि परम स्पष्ट स्तुष्टः पुष्टः सुभीक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुंठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्दोक्षज ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः
विस्तारः स्थावर स्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधन अनिर्विणः स्थविष्ठो भूधर्मयूपो महामख नक्षत्र नेमिर्नक्षत्री क्षम क्षामः समीहन यज्ञ इज्यो महिज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुक्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैकर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्त धर्मकृद्धर्मी सदसक्षरं शरम् अविज्ञाता सहस्रांशुर विधाता कृत लक्षण गभस्तिनेमिः सत्वस्थः सिंहो भूत महेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानिगम्यः पुरातनः शरीरभूत भृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः पुरुजित पुरुषोत्तमः विनियोजः सत्यसंधो दाशाहारः सात्वतां पतिः जीवो विनियता साक्षी मुकुंदो मित विक्रमः अभो निधृन्तात्मा महो दधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितमित्रः प्रमोदनः आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्री दशाध्यक्षो महाशृंगो कृतांतकृत् महावराहो गोविंदः सुषेणः कनकांगदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधर वेद्यः स्वांगोचितः कृष्णो दृढ़ संकर्षणोचितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुगंधाखंड परशुर तारुणो दविणप्रदः दिविस्पृक् सर्वदृग्व्यासो वाच स्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शांतो निष्ठा शांतिः परायण शुभांगः शांतिदः स्रष्टा कुमुदः कुवलेशय गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा संक्षिप्ता क्षेम कृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतांवरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लो कत्रयाश्रयः स्वक्षः स्वंगः शतानंदो नंदिर्ज्योतिगणेश्वरः विजितात्मा विधियात्मा सत्कीर्तिश्छन्न संशयः उदीर्णः सर्वतश्चक्षुर् अनीशः शाश्वत स्थिरः भूषयो भूषणो भूर्तिर्विशोकः शोकनाशनः अर्चिष्मान् अर्चितः कुंभो विशुद्धात्मा विशोधन अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमि निहावीरः शौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहाहरे कामदेवः कामपालः कामी कांतः कृतागमः अनिर्दैश्य वपो विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धन ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रिय महाकर्मो महाकर्मा महातेजा महोरग महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तवः स्तवप्रिय स्तोत्रम स्तुतिः स्तोता रणप्रियः पूर्णः पूरिता पुण्यः पूर्णकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्यपरायण सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पहा दर्पदो द्रप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिर्शताननः एको नैकः सभकः किं यतत्पद्मनुतत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः
सुवर्णवर्णो हेमांगो वरांगश्चंदनांगदी वीरहा विषमः शून्यो धृताशीर चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधर तेजो वृषो धृतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदि विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गे दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतं तु वर्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुंदो रत्मनाभः सुलोचनः अर्को वाजसनः शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाहदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोनिलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बरो चाळुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तेदः सप्तवाहनः अमूर्तिर्नभो चिन्त्यो भयकृद भयनाशनः अणुर्बृहत्कृशः स्थूलो गुणभ्रन्निर्गुणो महान् अधृत स्वधृत स्वास्यः प्राग्वंशो वंशवर्धन धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सर्वधर्मपरायणः अभिप्रायः प्रियायौर्यः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुत् भुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकचोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्यः स्वस्तिदः स्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिण अरौद्रः कुण्डली चक्री विक्रमयूर्जितशासनः शब्दातिघः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशिलो दक्षो दक्षिणः क्षमिणांवरः विदत्तमो वीतभय पूर्णश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीजितः मन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः जननो जन्मादिर्भीमो भीम पराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूभुवः स्वस्थरुस्तारः सविता प्रतितामः यज्ञो यज्ञपतिर्यज्वा यज्ञांग्यो यज्ञवाहनः यज्ञभृद् यज्ञकृद्घि यज्ञभुक् यज्ञसाधन यज्ञान्तकृतयज्ञ गुयमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देविकी नन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शाङ्ग्रगन्धवा गदाधर रथाङ्गपाणिर्शोभ्यः सर्वप्रहरणायुधः इति विष्णुसहस्रनाम स्तोत्र संपूर्णम्।